ओम शांति शांति शांति। नमस्कारः नमस्सर्वेभ्यः। जय श्री कृष्ण। वयम् अत्र तृतीये दिवसे समुपस्थिताः स्मः। श्रीमद्भगवद्गीतायाम् अत्र अध्ययनं कर्तुं श्रीभगवतः भगवान् श्रीकृष्णस्य वाणीं श्रोतुम् आस्वादयितुं समुपस्थिताः सर्वेपि धर्मप्रेमिणः अस्माकम् अत्र अस्मिन् कार्यक्रमे भवतां सर्वेषां हार्दम् अभिनन्दनं स्वागतं व्याहरामि। आचार्य चरणेषु प्रणमामि प्रणामान् निवेदयामि। तर्हि इदानीम् आचार्य चरणेषु मम निवेदनं यत्ते कृपया अद्यतनी अस्माकम् एषा कक्षा प्रारब्धा भवेत्, पुनश्च अस्माकं बोधस्य विशदीकरणं भवतु इति निवेदनम्। आचार्य चरणेषु शुभारम्भः। सरस्वती वंदनायाः पद्यम्। ओम ओम सरस्वती वंदना। ओम या कुन्देन्दु तुषारहार धवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्कर प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्म विचारसार परमा माद्यां जगद्व्यापिनीं वीणा पुस्तकधारिणीमभयदाढ्यान्धकारपहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरी भगवतीं बुद्धिप्रदां शरदाम्। ओम नमः सरस्वत्यै। ओम रामो राजमणि सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरतमो रामायतस्मै नमः। रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहम् रामेत्युत्कलयः सदा भवतु मे भो राम मामुद्धर। राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। ओम श्री साप सीतारामाभ्यां नमो नमः। नमो नमः। ओम भवतां सर्वेषां हार्दिकं स्वागतम् अभिनन्दनं च। अद्य अस्माकम् अहोभाग्यं यत् भारतदेशस्य ऐतिहासिक दिनमद्य श्रीराम जन्मभूमि यशः का वदति मध्ये न वदतु, कृपया अनम्यूट करोतु, म्यूट करोतु, म्यूट। तो आज बहुत ऐतिहासिक क्षण है। हम सब ने राम जन्मभूमि न्यास के कार्यक्रम को देखा। उसमें बहुत भव्य कार्यक्रम आदरणीय प्रधानमंत्री, देश के प्रधानमंत्री ने शिलान्यास किया। हम सब गदगद हो रहे हैं, आनंदित हो रहे हैं। अस्तु, सूचना थी कि वो ध्येय मंत्र एकवारम् अहं वदामि, कृपया सर्वेपि ध्येय मंत्र लिखिता स्यात् भवतां पार्श्वे। तत् सर्वैः उच्चारणं करणीयं। तस्य एकवारं मिलित्वा उच्चारणं कुर्मः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा वदामि संस्कृतं सदा
ध्यायामि संस्कृतं सम्यक् ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् संस्कृतमातरं वन्दे प्रतिदिनमेव एषः सङ्कल्पः अस्माभिः प्रतिदिनमेव उच्चारणीयः अस्ति। अतः सर्वेपि यथाशीघ्रं कंठस्थीकुर्वन्तु। इस ध्येय मंत्र का उच्चारण प्रतिदिन किया जाना है। सभी ने लिखा होगा अपने पास टिप्पणी पुस्तिका में, गीता की पुस्तक, टिप्पणी पुस्तिका, लेकर इत्यादि सब पास लेकर के बैठे होंगे, ऐसा मुझे विश्वास है। अस्तु ह्यः वयं कल हमने 5 श्लोकों की व्याख्या कर ली थी और अगले 5 श्लोकों का उच्चारण अभ्यास किया था। तो अद्य षष्ठ श्लोकतः आरभ्य दशम श्लोक पर्यन्तं व्याख्या क्रियते। अनन्तरम् अग्रे श्लोक नूतन श्लोकानाम् उच्चारणाभ्यासं करिष्यामः। षष्ठः श्लोकः अस्ति अद्य युधामन्युश्च विक्रान्त उत्तमौजश्च वीर्यवान् सौभद्रौ द्रौपदेयाश्च सर्व एव महारथाः। अब इस श्लोक के अन्वय को देखेंगे। इस श्लोक का अन्वय है युधामन्योः पदच्छेद युधामन्योः च विक्रान्तः उत्तमौजाः च वीर्यवान् सौभद्रः द्रौपदेयाः च सर्वे एव महारथाः। अन्वयः एवमेव अस्ति एतस्य युधामन्योः वीर्यवान् उत्तमौजा सौभद्रा द्रौपदेयाश्च अत्र एवं एते सर्वेपि द्रौपदेया सर्वे एव महारथाः। एषः अन्वयः अस्ति। इदानीं पदपरिचयं किञ्चित् पश्यामः। अत्र युधामन्योः अकारान्त पुल्लिंग प्रथमा व्यक्ति एकवचनस्य शब्दः पदम् अस्ति। च अव्यय युधामन्यु च अव्ययपदम् अस्ति। महारथाः अकारान्त पुल्लिंग प्रथमा व्यक्ति एकवचनस्य रूपम् अस्ति। चेकिदानः अत्रापि अकारान्त पुल्लिंग प्रथमा व्यक्ति एकवचनम् अस्ति। वीर्यवान् वीर्यवत् शब्दः तकारान्त पुल्लिंग शब्दः अस्ति। अत्र प्रथमा एकवचनस्य रूपम् अस्ति। कुन्तिभोजः अकारान्त सौभद्रौ सौभद्रः अत्र सुभद्रायाः पुत्रः सौभद्रः अत्र अकारान्त पुल्लिंग शब्दः प्रथमा व्यक्ति एक। द्रौपदेयाश्च द्रौपदेय अकारान्त पुल्लिंग प्रथमा व्यक्ति बहुवचनस्य रूपम्। सर्वे एव महारथाः सर्वे अत्र सर्व शब्द सर्वनाम पदमस्ति। प्रथमा व्यक्ति बहुवचनस्य रूपम्। एव अव्ययपदमस्ति। महारथाः महारथ प्रथमा व्यक्ति बहुवचनस्य रूपम् एवं महायते। एषः अत्र पदपरिचयः अस्ति। इदानीं पदार्थम् अवगच्छामः। पदार्थस्य नाम्ना स्पष्टमेव अस्ति। अत्र यहाँ पर दुर्योधन जो है वो बता रहा है कि पांडवों की सेना में युधामन्यु विक्रांत
उत्तमौजा, वीर्यवान, सौभद्रः। सौभद्रा कल हमने बात की थी इस पर। सुभद्रायाः पुत्रः इत्युक्ते 5 पांडवों के 5 पुत्र हैं, उनके नाम भी कल बता दिए थे। युधिष्ठिरस्य पुत्रः प्रतिविंध्य, भीमसेनस्य सुत्सोमः, अर्जुनस्य श्रुतकीर्ति, नकुलस्य शतानीकः तथा सहदेवस्य श्रुतसेन। एवं एते सर्वेपि सौभद्रेयः। सौभद्रः सुभद्रायाः पुत्रः। पुनः द्रौपदेयाश्च। द्रौपदेयाः इत्युक्ते द्रौपदी पुत्रः। द्रौपदेय अत्र कः अस्ति? द्रौपदेय अत्र अभिमन्यु। एवं च एते सर्वेपि महारथः। महारथः इत्युक्ते महारथी सः भवति या 10,000 योद्धिभिः युद्धं कर्तुं यस्य सामर्थ्यं भवति। जो 10,000 योद्धाओं के साथ अकेला युद्ध करने में समर्थ होता है उसे महायोद्धा महारथा एवं कथ्यते। एवं एतस्य श्लोकस्य अभिप्रायः एवं अस्ति। तो इस श्लोक का अभिप्राय स्पष्ट हो गया होगा। स्पष्टम? श्लोक का अभिप्राय स्पष्ट हो गया? हरिओम। नमो नमः। आचार्य जी, आपने आप जो मेरा नाम विद्या लक्ष्मी, आपने आप जो बताया है ना, सौभद्र है, अभिमन्यु सौभद्र है, और द्रौपदियों का नाम भी तो आपने कल बताए थे ना, प्रतिविंध्य, सुत्सोमादि। आपने उल्टा दिया है। सत्य सत्यम सत्यम। द्रौपदी, हाँ सत्यम। सौभद्र इत्युक्ते अभिमन्यु। द्रौपदेयाश्च, हाँ द्रौपदेयाश्च द्रौपदी पुत्राः पंच पांडवाः। पंच पांडवपुत्राः येषाम् अश्वत्थामा युद्धे पांडवाः इति मत्वा तेषां हत्यां कृतवान् आसीत्। ते पंच द्रौपदेयाः। भवतु, धन्यवादः। कदाचित् एवं मस्तिष्के अन्य विषय आयाति। अस्तु, षष्ठः श्लोकः, सप्तमः श्लोकः। इदानीम् अत्र दुर्योधनः स्वस्य सैन्यस्य वर्णनं कुर्वन् अस्ति। इदानीं यावत् तो पांडवानां सैन्यस्य वर्णनम् इदानीं वदति स। अस्माकं तु विशिष्टाये तान् निबोध द्विजोत्तम, नायकामं सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते। श्लोक में एक बार पुनः वदनस्मि, यद्यपि बहुनां कंठस्थ जातः स्यात्। अस्माकं तु विशिष्टाये तान् निबोध द्विजोत्तम, नायकामं सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते। एवं पदच्छेदः अस्माकं तु विशिष्टा ये तान् निबोध द्विजोत्तम, नायकाः मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते। एवं एषः पदच्छेदः अस्ति। अन्वयः द्विजोत्तम अस्माकं तु ये विशिष्टाः तान् निबोध मम सैन्यस्य नायकाः तान् ते संज्ञार्थं ब्रवीमि। एवं एषः अन्वयक्रमः अस्ति। एकवारं पुनः पश्यामः। द्विजोत्तम अस्माकं तु ये विशिष्टाः तान् निबोध मम सैन्यस्य नायकाः तान् ते संज्ञार्थं ब्रवीमि। एषः अन्वयक्रमः अस्ति। पदपरिचयं पश्यामः। श्रूयते ध्वनि? सर्वे शृण्वन्ति वा? हरि ओम। आं श्रूयते महोदय। आं महोदय। अस्तु अस्तु अस्तु। हाँ, इदानीं परिचयं पश्यामः। पदपरिचय अस्माकम्। अस्मत् शब्द षष्ठी विभक्ति सर्वनाम शब्द पदं दकारान्त सर्वनाम पदमस्ति। षष्ठी व्यक्ति बहुवचने स्वरूपं। त्रिषु लिङ्गेषु समान रूपेण भवति। एतत् विशिष्टा विशिष्ट अकारान्त पुल्लिङ्ग
प्रथमा बहुवचनस्य रूपं, तान् तत् सर्वनाम पुल्लिंग शब्द द्वितीय बहुवचनस्य रूपम् अस्ति द्विजोत्तम। अत्र अकारान्तस्य पुल्लिंग संबोधने अस्ति द्विजोत्तम। मम अस्मत् शब्दः सर्वनाम पदमस्ति षष्ठी व्यक्ति एकवचनस्य रूपं। संज्ञार्थम् अकारान्त नपुंसकलिङ्ग द्वितीय व्यक्ति एकवचनस्य क्रियाविशेषणमस्ति एतत्। ते अत्र युष्मत् शब्दरूप पदमस्ति, युष्मत् मूल शब्दः अस्ति अत्र, तत्र चतुर्थी व्यक्ति एकवचने तुभ्यं तथा ते इति रूपद्वयं भवति। अतः अत्र ते इत्युक्ते तुभ्यं चतुर्थी व्यक्ति एकवचनस्य रूपमस्ति। तु अव्ययपदमस्ति, न व्ययति इति अव्ययं, यस्य परिवर्तनं न भवति, विकृति न यस्मिन् पदे भवति तत् अव्ययपदमिति कथ्यते। सदृशं त्रिषु लिंगेषु सर्वासु च विभक्तिषु वचनेषु सर्वेषु जन्ना व्येति, अर्थात विभक्ति वचन इत्यादि के कारण तस्मिन् परिवर्तनं न। तु ये यत् दगारान्त शब्दः सर्वनाम पुल्लिंग प्रथमा बहुवचनमस्ति। निबोध नि उपसर्ग विदुद्ध बुद्ध धातु अस्ति अत्र, प्रश्नैपदी कर्तृ लोट लकार मध्यम पुरुष एकवचनस्य रूपमस्ति। नायकः नायक अकारान्त पुल्लिंग प्रथमा व्यक्ति बहुवचनस्य रूपं। सैन्यस्य अत्र सैन्य पदमस्ति, अकारान्त नपुंसकलिङ्ग पुनः षष्ठी व्यक्ति एकवचन सैन्यं, षष्ठी व्यक्ति एकवचने सैन्यस्य। ब्रवीमि ब्रूय धातु कर्तृ लट् लकार प्रथम पुरुष एकवचनस्य रूपम्। एवं पद परिचयः। इदानीं पदार्थम् अवगच्छामः। द्विजोत्तम अत्र दुर्योधनः स्वगुरुं द्रोणाचार्यं द्विजोत्तम इति संबोधनं कृत्वा संबोधयति। हे द्विजोत्तम, हे गुरुदेव, हे द्रोणाचार्य, अस्माकं तु इत्युक्ते अस्माकं कौरवाणां तु विशिष्टाः इत्युक्ते विशेषाः असाधारणाः ये के ये योद्धारः युद्धं कर्तुं तत्पराः सन्ति। तान् ये युद्धं कर्तुं तत्पराः तान् निबोध अवगच्छ जानीहि। मम आत्मानं वदति सः दुर्योधनस्य, मम सैन्यस्य मम सेनायाः नायकाः नेतारः ये सेनापतयः तान् नायकान् ते भवते तुभ्यं संज्ञार्थं सम्यक् ज्ञानार्थं ब्रवीमि वदामि। अर्थात हे गुरुदेव, मम सैन्ये ये विशिष्टा सेनापतयः नायकाः च सन्ति, तान् भवान् जानाति एव, यद्यपि सर्वान् अवगच्छति एव, यद्यपि सर्वेपि भवतः अधिकांशाः तु शिष्याः एव भवतः अनुचराः एव सन्ति, तथापि भवतः ज्ञानार्थं तेषां नामानि अहं स्मारयामि। के सन्ति तेषां नामानि? हे ब्राह्मण श्रेष्ठ, हे द्विज श्रेष्ठ, अपने पक्ष में जो भी प्रधान, जो भी मुख्य सैनिक सेना में हैं, उनको आप समझ लीजिए, जान लीजिए। आपकी जानकारी के लिए, आपके संज्ञान के लिए, मेरी सेना में जो सेनापति जो नायक हैं, मैं उनके बारे में आपको बतलाता हूं। स्पष्टम? हरि ओम। हरि ओम। आम स्पष्टं महोदय। अस्तु, अग्रिमः श्लोकः। इदानीं दुर्योधनः नामानि वदति। भवान् भीष्मश्च कर्णश्च कृपश्च, भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जय अश्वत्थामा विकर्णश्च सोमदत्तिस्तथैव च। एक बार पुनः वदनस्मि श्लोकम्। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जय अश्वत्थामा विकर्णश्च सोमदत्तिस्तथैव च। पदच्छेदः। भवान् भीष्मः च कर्णः च कृपः च समितिञ्जय अश्वत्थामा विकर्णः
च सोमदत्तिः तथा एव च। एवं पदच्छेदः अन्वयक्रमः भवान्, भीष्मः, कर्णः, समितिञ्जयः च कृपाचार्यः, अश्वत्थामा, विकर्णः तथैव सोमदत्तिः सन्ति इति अभिप्रायः। पद परिचयः भवान् भवत् मूल शब्दः अस्ति, अत्र मूल पदं तत्र प्रथमा व्यक्ति एकवचनस्य रूपमस्ति, च अव्ययपदमस्ति, कृपः अकारान्त पुल्लिंग प्रथमा व्यक्ति एकवचनस्य रूपम्। अश्वत्थामा, अश्वत्थामन् शब्दः अस्ति मूल शब्दः, अत्र अश्वत्थामन् हलन्त नकारान्त पुल्लिंग शब्दः, प्रथमा व्यक्ति एकवचनस्य रूपम्। सोमदत्ति इकारान्त पुल्लिंग प्रथमा व्यक्ति एकवचनस्य रूपम्। एव अव्ययपदं भीष्मः अकारान्त पुल्लिंग प्रथमा व्यक्ति एकवचनस्य रूपम्। कर्णः अकारान्त पुल्लिंग प्रथमा एकवचनम्। समितिञ्जयः अत्रापि अकारान्त पुल्लिंग प्रथमा व्यक्ति एकवचनस्य रूपम्। विकर्णः अत्रापि अकारान्त पुल्लिंग प्रथमा एकवचनम्। तथा अव्ययपदमस्ति, च अव्ययपदमस्ति। एवम् अत्र एषः अस्ति पदपरिचयः। व्याकरण दृष्ट्या पश्यामः चेत् भीष्मः च विसर्ग संधि अस्ति, अत्र कर्णस्य अत्रापि विसर्ग संधि अस्ति, कृपश्च अत्रापि विसर्ग संधि अस्ति, विकर्णश्च अत्रापि विसर्ग, सर्वत्र विसर्ग संधि अस्ति। सोमदत्तिस्तथैव च अत्रापि विसर्ग, तथा एव अत्र वृद्धि संधि अस्ति। समस्त पदानि अपि सन्ति अत्र। समितिञ्जय अत्र समितिं जयति इति समितिञ्जयः उपपद समासः अस्ति। अत्र अश्वत्थामा, अत्र अश्वस्य इव स्थामा, स्थामा इत्युक्ते स्थिति, अश्वस्य इव स्थिति, स्थामा यस्य सः, बहुव्री अन्यपद प्राधान्यमस्ति अत्र, तस्मात् अत्र बहुव्री समासः अस्ति। पुनश्च विकर्णः विशिष्टौ करणौ यस्य सः, विशिष्टौ करणौ यस्य से अन्यपद प्राधान्यम् अत्रापि अस्ति, अतः बहुव्री समासः। पुनश्च सौमदत्ति, सौमदत्ति अत्र सोमदत्त इय प्रत्ययः अस्ति। अत्र सोमदत्तस्य अपत्यं पुमान्, तेन वृद्धिः अस्ति अत्र, अतः सौमदत्ति इति पदमस्ति, तद्धितान्तपदम् इदम्। इदानीं पदार्थं पश्यामः। पदार्थं पश्य, पदार्थे अस्ति भवान्। भवान् इत्युक्ते भवान् द्रोणाचार्यः, गुरु द्रोणाचार्यः अस्ति। भीष्मः, भीष्म पितामहः अस्माकं पितामहः अस्ति। कर्णः अस्ति। समितिञ्जयः, समितिञ्जयः अत्र विशेषणमस्ति कृपाचार्यस्य। तथा च अश्वत्थामा तत्र गुरुद्रोणाचार्यस्य पुत्रः। विकर्णः तथा एव सोमदत्तिः। सोमदत्ति इत्युक्ते सोमदत्तिः कस्य पुत्रः अस्ति एकवारं विशिष्टं। सोमदत्तस्य पुत्रः भूरिश्रवा। सोमदत्तिः सोमदत्तस्य पुत्रः अस्ति, तस्य नाम अस्ति भूरिश्रवा। एवं अत्र एते सर्वे अपि अत्र विशिष्टम् अस्ति। अत्र अश्वत्थामा अलिर्व्यासो हनुमांश्च विभीषण कृपा परशुरामश्च सप्तेते चिरंजीविना। अत्र अश्वत्थामा तथा कृपाचार्य अस्माकं शास्त्रे एवं उक्तमस्ति यत् अश्वत्थामा बलिर्व्यासः हनुमांश्च विभीषण कृपा परशुरामश्च सप्तेते चिरंजीविना। पुनः अष्टमः अत्र मार्कण्डेयः अपि अस्ति। एवं पद्मपुराणे कथितमस्ति अश्वत्थामा बलिर्व्यासो हनुमांश्च विभीषण कृपा परशुरामश्च सप्तेते चिरंजीविना। पुनश्च अष्टमः मार्कण्डेयः अपि अस्ति। एवं एतेषु कृपाचार्य तथा अश्वत्थामा एते चिरंजीविनः सन्ति। अर्थात अभिप्रायः
एवं स्पष्ट यत् अत्र दुर्योधनः स्वस्य सैन्यशक्तेः वर्णनं कुर्वन् वदन् अस्ति यत् भवान् अस्ति अत्र भीष्म अस्माकं पितामहः भीष्म अस्ति, कर्णः अस्ति, कृपाचार्य अस्ति, अश्वत्थामा अस्ति, विकर्णः अस्ति, भूरिश्रवा च एते भवन्तः सर्वे अपि मम सैन्यबलम् अस्ति इति अभिप्रायः। अर्थात आप द्रोणाचार्य गुरुदेव, आप पितामह भीष्म तथा कर्ण और संग्राम में विजय प्राप्त करने वाले कृपाचार्य तथा वैसे ही अश्वत्थामा, क्योंकि आप दोनों ही तो चिरंजीवी हैं, आपका तो कोई कुछ बिगाड़ ही नहीं सकता है। और फिर विकर्ण और सोमदत्त पुत्र भूरिश्रवा, सोमदत्त के पुत्र भूरिश्रव, आप सभी इस हमारी सेना में सम्मिलित हैं। स्पष्टम? हरिओम। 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 स्पष्टम? स्पष्ट। अस्तु। नवमः श्लोकः। अन्ये च बहवः शूराः, अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। यदा हम श्लोकोच्चारणं करोमि तेन सह श्लोकस्य उच्चारणस्य अभ्यासः अपि करणीयः। अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। इदानीम् अत्र अग्रे वर्णनं करोति दुर्योधनः यत् पदच्छेद अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। एषः पदच्छेदः अन्वयक्रमः अस्ति। नानाशस्त्रप्रहरणाः शूराः सर्वे युद्धविशारदाः अन्ये च बहवः मदर्थे त्यक्तजीविताः सन्ति। पदपरिचय अहं कतिचन दिनानि पदपरिचयं वदिष्यामि, अनन्तरं पदपरिचयः स्वयम् एव करणीयः भविष्यति। शनैः शनैः भवतां ज्ञानं भविष्यति एव, बहूनां तु स्यात् एव। अन्य पदम् अस्ति यत्र सर्वनाम पदं प्रथमा व्यक्ति बहुवचनस्य रूपं बहवः बहु, अत्र उकारान्त पुल्लिङ्ग शब्दः अस्ति प्रथमा बहुवचनस्य रूपं। मदर्थे अव्ययपदमस्ति नानाशस्त्रप्रहरणाः, अत्र अकारान्त पुल्लिङ्ग शब्द प्रथमा व्यक्ति बहुवचनस्य रूपं। युद्धविशारदः, युद्धविशारद प्रथमा व्यक्ति अकारान्त पुल्लिङ्ग प्रथमा बहुवचनस्य रूपं। च अव्ययः, अव्यय न व्ययति, यस्य परिवर्तनं नास्ति। ऐसे बहुत से शब्द इसमें च अत्र तत्र कुत्र यत्र सर्वत्र वही अद्य श्व ऐसे बहुत से शब्द होते हैं जो अव्यय पद कहते हैं, इनमें कोई परिवर्तन नहीं होता है, आता है अव्यय। च अव्ययः। शूराः अकारान्त पुल्लिङ्ग प्रथमा व्यक्ति बहुवचनस्य रूपं। त्यक्तजीविताः, त्यक्तजीवित अकारान्त पुल्लिङ्ग शब्द प्रथमा बहुवचनस्य रूपं। सर्वे अकारान्त पुल्लिङ्ग सर्वनाम पदमस्ति प्रथमा बहुवचनस्य रूपम् अस्ति। एवं पदपरिचय। पदार्थं पश्यामः इदानीम्। अन्ये अपरे व्याकरणं च पूर्वं व्याकरणं पश्यामः। अत्र व्याकरणं पश्यन्तु। शूरा मदर्थे, शूराः मदर्थे, अत्र विसर्ग संधि, विसर्गस्य लोपः अस्ति, अत्र विसर्ग संधि अस्ति। त्यक्तजीविताः, अत्र समस्तपदमस्ति। त्यक्तं जीवितं यैः ते, अर्थात येषां जीवनस्य इच्छा नास्ति। त्यक्तं जीवितं यैः ते त्यक्तजीविताः बहुव्रीहि समासः अस्ति अत्र। नानाशस्त्रप्रहरणाः,
नाना विधानि शस्त्राणि नाना शस्त्राणि, पुनः नाना शस्त्राणि प्रहरणानि येषां ते बहुव्रीहि समासास्ति अत्र। नाना शस्त्रों के प्रहार करने में, चलाने में युद्ध विशारदा, युद्धे विशारदा, युद्ध विशारदा युद्ध निपुणा, नाना शस्त्रों से युद्ध करने में निपुण, ऐसा हिंदी में यदि कहें तो युद्ध विशारदा युद्धे विशारदा, अत्र सप्तमी व्यक्ति अस्ति अतः सप्तमी तत्पुरुष समासः। एवं अत्र व्याकरणंशः। इदानीं पदार्थं पश्यामः। अन्ये इतरे बहवः अनेके शूराः योद्धारः पराक्रमिणा मदर्थे मम कृते त्यक्तजीविताः अर्पितप्राणाः सर्वं समर्पितवन्तः ये सन्ति। नाना शस्त्र प्रहरणः अनेकविध शस्त्र विद्यायां निपुणाः सर्वे सकलाः युद्ध विशारदा समर निपुणाः। एवं अत्र अभिप्रायः कः अस्ति, अत्र इदानीम् एषा दुर्योधनः वदति न केवलम् एतावत्, पूर्वं यदुक्तम् अस्ति एतावन्तः एव न, अन्येपि बहवः अनेके मदर्थं प्राणान् समर्पयितुं सिद्धाः तत्पराः, बहुविधानि प्रहार साधनानि शस्त्राणि धृतवन्तः, स्मर युद्ध निष्णाताः विक्रमिणः पराक्रमिणः सैन्ये मम सेनायां अस्ति इति। अर्थात और भी अन्य और भी मेरे लिए जीवन की आशा त्याग देने वाले बहुत से शूरवीर अनेक प्रकार के शस्त्रों को का संचालन करने में यो सिद्ध हस्त हैं, सुसज्जित हैं और सबके सब युद्ध में निपुण हैं, सबके सब युद्ध में एक से एक बढ़कर हैं, ऐसा अभिप्राय दुर्योधन ने स्पष्ट किया। पुनः अंतिम श्लोक अद्यतन अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम्। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम्। पदच्छेदः अपर्याप्तं तत् अस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तु इदम् एतेषां बलं भीमाभिरक्षितम्। इदानीम् एतस्मिन् श्लोके दुर्योधनः संदेह पदः अस्ति, तस्य मनसि संशय अस्ति। हम जानते हैं कि पांडवों की सेना कितनी थी, किसी को पता है? पांडवों की सेना कितनी थी? 7 अक्षौणी। पांडवों की सेना 7 अक्षौणी, मैंने लिखा भी है, व्हाट्सएप पे लिखा हुआ है मैंने वो। और कौरवों की सेना 11 अक्षौणी। 11 अक्षौहिणी है, और उसका कितना सारा होता है, 39 लाख कुछ बनती है। इसी तरह से जो घोड़े हाथी ये सब हैं, उनकी संख्या को मिला लेंगे तो ये करोड़ों से ऊपर, करोड़ से भी ऊपर संख्या जाती है इस प्रकार से। तो 39 लाख 36 हजार कुछ ऐसी संख्या मैंने लिखी थी शायद, इतनी तो सैन्य बल था। उसमें 11 अक्षौणी सेना, 11 अक्षौणी सेना जो है वो कौरवों की सेना होने के बावजूद भी यहाँ दुर्योधन संदेह व्यक्त कर रहा है। किम अपर्याप्तम तदस्माकम, अतः अन्वयम् अस्माकं भीष्माभिरक्षितं तद्बलम् अपर्याप्तम् इदं तु एतेषां भीमाभिरक्षितं बलं पर्याप्तम अस्ति। यहाँ संदेह में है दुर्योधन, क्या? पहले पद परिचय देख लेते, फिर स्पष्ट करूंगा इसको। अपर्याप्तम, अपर्याप्त अकारांत नपुंसक लिंग प्रथम एकवचनम। अस्माकम, अस्मत् शब्द
अहम अवाम वयम षष्ठी व्यक्ति बहुवचने मम आवयो अस्माकम एवं रूपाणि बनती सर्वनाम षष्ठी बहुवचन से रूपम। भीमाभिरक्षितम अकारांत नपुंसकलिंग प्रथमा एक वचन से रूपम। तु अव्यय पदमस्ति। एतेषाम एतत् शब्द सर्वनाम पदमस्ति अतः षष्ठी व्यक्ति बहुवचन से एतस्य एतयो एतेषाम एवं तत् तद सर्वनाम नपुंसक प्रथम व्यक्ति एक वचन से रूपम। बलम अकारांत नपुंसकलिंग प्रथमा एक वचनम। पर्याप्तम अकारांत नपुंसकलिंग प्रथमा व्यक्ति एक वचनम। इदम इदमपि सर्वनाम पदमस्ति नपुंसक प्रथमा एक वचन से रूपमस्ति। भीमाभिरक्षितम अकारांत नपुंसकलिंग प्रथमा एक वचनस्य रूपमस्ति। व्याकरणांशं पश्यामः यदि तर्हि अपर्याप्तं तदस्माकं। अपर्याप्तं मकारस्य अनुस्वारः अस्ति, अत्र अनुस्वार संधि। तदस्माकं तत् अस्माकं तकारस्य दकार ताको द हुआ यहाँ पर दम अ में मिल गया, इसलिए अत्र जषत्व संधि अस्ति। तदस्माकं बलम अत्र मकारस्य अनुस्वार संधि। बलम भीमाभिरक्षितम बलम यहाँ भी माँ को अनुस्वार हुआ है, मकार से अनुस्वार अनुस्वार संधि। भीमाभिरक्षितम अत्र भीम अभिरक्षितम भीमाभिरक्षितम दीर्घ संधि अस्ति। तु इदम अत्र गुण यण संधि ई को उ को वाह हुआ है, अतः यण संधि। पर्याप्तम तु इदम पर्याप्तम मकार का अनुस्वार है, पर्याप्तम तु इदम। एतेषाम मकार का अनुस्वार संधि। बलम भीमाभिरक्षितम मकार से अनुस्वारः। इदानीं समस्त पदानि पश्यामः। अपर्याप्तम न पर्याप्तम इति अपर्याप्तम पर्याप्त नहीं है, न पर्याप्तम नहीं, अत्र न को अ हो गया है, इसलिए अपर्याप्तम नय तत्पुरुष समासः। भीमाभिरक्षितम भीष्माभिरक्षितम भीष्मेण अभिरक्षितम तृतीया भीष्मेण तृतीया भक्ति अस्ति, इसलिए यहाँ पर तृतीया तत्पुरुष समासः। भीमाभिरक्षितम भीमेन अभिरक्षितम, यहाँ भी भीमेन तृतीया व्यक्ति एक वचन से रूपम, इसलिए यहाँ भी तृतीया तत्पुरुष समासः। पर्याप्तम एतस्य पदस्य व्युत्पत्ति कथम अस्ति। परिउपसर्ग आप धातु त प्रत्यय तेन भवति पर्याप्त। नपुंसके तत्र पर्याप्तम इति रूपं सिद्धं भवति। इदानीं पदार्थं पश्यामः। अस्माकं अस्माकं स्वस्य कृते प्रयोगं करोति दुर्योधनः। दुर्योधनः भवति अस्माकम् इत्युक्ते कौरवाणां। भीष्माभिरक्षितं भीष्म द्वारा संरक्षितं। तद्बलं तत्सैन्यं तत्सैन्यं कियदस्ति। एकादश क्षोणी सैन्यं यदस्ति। यहाँ भगवता कृष्णस्य नारायणी सेना या अस्ति सापि पांडवा कौरवाणां पार्श्वे अस्ति। यतो ये जब भगवान कृष्ण के पास लेने के लिए गए थे तो दुर्योधन ने नारायणी सेना मांगी थी, इसलिए उसको वो मिली थी, इसलिए इनकी 11 क्षोणी सेना है। तो तद्बलम तत्सैन्यम अर्थात 11 क्षोणी सैन्यम यदस्ति अपर्याप्तम। यहाँ संदेह कर दिया कि ये पर्याप्त नहीं है। असमर्थम एतेषाम तो क्यों, क्योंकि भीष्माभिरक्षितम भीष्म जो है हमारे पितामह हैं और वो उभय पक्ष लेने वाले हैं। इसको संदेह है यहाँ पर कि भीष्म सदा ही दोनों पक्षों की बात करते हैं, इसलिए मुझे इस सेना के ऊपर भी संदेह है, क्योंकि भीष्म पांडवों का पक्षधर भी हैं। तो अपर्याप्तम असमर्थम तु एतेषां पांडवानां पुनः एतेषां तु पांडवानां पुनः भीमाभिरक्षितम भीमेन अभिरक्षितम भीम द्वारा भीमेन संरक्षितम अस्ति। इदं बलम इदं सैन्यं पर्याप्तम समर्थम, क्योंकि भीमस्य तु केवलम एक पक्षीय निर्णय यतो हि स तु पांडव पक्षीय एव अस्ति, अतः मम अत्र संदेहः। एवं यहाँ पर दुर्योधन ने ये बात कही कि यद्यपि अस्माकं सैन्यस्य रक्षका भीष्म पितामह, यद्यपि अत्र संदेहः अस्ति तस्य, यद्यपि अस्माकं सैन्यस्य रक्षका भीष्म पितामह तथापि सैन्यमिदम् असमर्थम, क्योंकि भीष्म पितामह यद्यपि अस्माकं पितामह परंतु तस्य
यथा अस्माकं तस्य इदानीं पांडव अस्माभिः सह स्थातव्यं, तस्य विवशता अस्ति, उसकी मजबूरी है हमारे साथ रहना, लेकिन वो पांडवों का पक्षधर भी हैं। अतः पांडवानां सैन्यस्य रक्षकः यद्यपि भीमः तथापि तत्सैन्यम् अत्यंतं समर्थम् अस्ति इति मम प्रतिभाति इति, ऐसा मुझे लगता है कि यद्यपि हमारी सेना के रक्षक भीष्म पितामह हैं, परंतु भीष्म पितामह जैसे हमारे पक्ष में हैं वैसे ही वे कौरव पांडवों के पक्षधर भी हैं। इसलिए मुझे ये सेना ज्यादा पक्षोणी होने के बावजूद भी मुझे उनके साथ लड़ने के लिए ये पर्याप्त नहीं दिख रही है। पांडवों के सैन्य की रक्षा करने वाला यद्यपि भीम है, तो भी उनकी सेना जो है हमारी सेना के समक्ष पर्याप्त प्रतीत हो रही है। ऐसा करके अद्य दश श्लोक पर्यन्तमयं याः उच्चारणाभ्यासं कृतवन्तः। हरि ओम। हरि ओम। हाँ जी, हरि ओम। कस्यापि संदेह, किसी का कोई संदेह हो? नमो नमः महोदय, ये नानाशस्त्रप्रकरणाः अस्ति किल, तस्य समासः कः? नाना शस्त्र प्रहरणः, नाना शस्त्र, हाँ हाँ, नाना शस्त्राणि प्रहरणानि, नाना शस्त्राणि प्रहरणानि येषां ते, बहुव्रीहि समासः अस्ति अत्र। अस्तु, धन्यवादः। हाँ, अस्तु, इदानीम् एकादश श्लोकतः अग्रे उच्चारणाभ्यासं कुर्मः। एकादशः श्लोकः। इदानीं रविदत्त जी, हरि ओम। हरि ओम। रविदत्त जी, रविदत्त जी दाई, अस्तु, अन्य म्यूट। हरि ओम। हाँ गुरुजी। हाँ, कौन बोल रहे हैं आप? रमेश बोल रहा हूँ जी, जींद से। अस्तु, आप बोल सकते हैं पीछे, जैसे मैं एक एक चरण बुलवाऊंगा। जी बोलूंगा मैं। जी, तो चलिए। एकादशः श्लोकः, 11वां श्लोक। अयनेषु च सर्वेषु, अयनेषु च सर्वेषु, यथा भागमवस्थिताः, यथा भागं वस्थिता, यथा भागमवस्थिताः, यथा भागं वस्थिता, यथा भागमवस्थिताः, यथा भागम् अवस्थिताः, भीष्ममेवाभिरक्षन्तु, भीष्ममेवाभिरक्षन्तु, भवन्तः सर्व एव हि। भवन्तः सर्व एव हि। पुनः अयनेषु च सर्वेषु, अयनेषु च सर्वेषु, यथा भागमवस्थिताः, यथा भागम् अवस्थितः, भीष्ममेवाभिरक्षन्तु, भीष्ममेवाभिरक्षन्तु, भवन्तः सर्व एव हि। भवन्तः सर्व एव हि। बस ठीक है, बहुत अच्छे। अब कोई और दूसरा अनम्यूट करे, अन्य कोई करे अनम्यूट अपना। हरि ओम महोदय। हाँ, भवती करोतु इदानीं। 12 श्लोकस्य भवती अनुवाचनं करोतु। तस्य संजनयन् हर्षं, तस्य संजनयन् हर्षं, कुरु वृद्धः पितामहः, कुरु वृद्धः पितामहः, सिंहनादं विनद्योच्चैः, सिंहनादं विनद्योचैः, शङ्खं दद्भौ प्रतापवान्,
शङ्खं दद्मौ प्रतापवान् पुनः तस्य संजनयन् हर्षम् तस्य सञ्जनयन् हर्षम् कुरु वृद्धः पितामहः कुरु वृद्धः पितामहः सिंहनादं विनद्योच्चैः सिंहनादं विनद्योचैः शङ्खं दद्मौ प्रतापवान्। शङ्खं दद्मौ प्रतापवान्। अस्तु, भवत्या उच्चारणं तु मत्तः अपि उत्तमः अस्ति। इदानीम् अन्यः कश्चित् तत्र अन्म्यूट् करोतु। धन्यवादः महोदय। अन्यः कोऽपि अन्म्यूट् करोतु। यस् भवती वदतु, इदानीम् अनुवाचनं करोतु। ततः शङ्खाश्च भैर्यश्च ततः शङ्खाश्च भैर्यश्च ततः शङ्खाश्च भैर्यश्च ततः शङ्खाश्च भैर्यश्च पाणवानकगोमुखाः पाणवानकगोमुखाः सहसैवाभ्यहन्यन्त सहसैवाभ्यहन्यन्स्य शब्दस्तु मूलोऽभवत्। सः शब्दस्तु मूलोऽभवत्। ततः शङ्खाश्च भैर्यश्च ततः शङ्खाश्च भैर्यश्च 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 पाणवानकगोमुखाः पाणवानकगोमुखाः सहसैवाभ्यहन्यन्त सहसैवाभ्यहन्यन्त शब्दस्तु मूलोऽभवत्। सशब्दस्तु मूलोऽभवत्। भवतु। भवत्याः नाम किमस्ति? अंजलि। कुतः? अंजलि पिसाट। कुतः, कहाँ से हो आप? मैं मुंबई से हूँ। एवं वा, मुंबई तः अस्ति। किं करोति? मैं गृहिणी अस्मि। अस्तु अस्तु अस्तु, बहुत अच्छा। धीरे धीरे करके बहुत बढ़िया अभ्यास हो जाएगा। और कोई बोले? अब अन्य अनम्यूट करें। और कोई? वदतु। का अस्ति भवती? पूनम शर्मा वा? पूनम हरि ओम। हरि ओम। पूनम शर्मा अस्मि अहम्। अस्तु। हरि ओम। अस्तु। हरि ओम। हरि ओम। हरि ओम। हरि ओम। तथा अनुवाचन करिए। हरि ओम तथा। नमो नमः। अब आप बोलिए। अस्तु, पीछे आप बोलिएगा श्लोक। तथा श्वेतैर्खैर्युक्ते महते स्यन्दने स्थितौ हाँ जी पूनम जी, भवत्याः ध्वनिः न श्रूयते। माधव पाण्डवश्चैव माधवः पाण्डवाश्चैव दिव्यौ शङ्कौ प्रदधमतो दिव्यौ शङ्खौ मतौ। भवत्याः ध्वनिः स्पष्टं नायाति। पुनः तथा पुनः वदामि अहम्। पुनः तथा श्वेतैर्खैर्युक्ते ततः श्वेतैर्हयैर्युक्ते
महति स्यन्दने स्थितौ स्यन्दने माधव पाण्डवाश्चैव माधवः पाण्डवाश्चैव दिव्यौ शङ्कौ प्रदधमतो दिव्यौ शङ्कौ प्रदत्तौ अस्तु इदानीम् अग्रिमं श्लोकम् अन्य कश्चित् अन्म्यूट् करोतु अगला श्लोक रवि दत्त आप भवान् वदतु ओम ओम महोदय ध्वनि श्रूयते महोदय हाँ श्रूयते ओम अहं वदामि पांचजन्यं हृषीकेशो पांचजन्यं हृषीकेशो देवदत्तं धनञ्जय देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खम् पौण्ड्रं दद्मौ महाशङ्खम् भीमकर्मावृकोदरः भीमकर्मावृकोदरः अन्तिम श्लोकः एकवारम् एतं पांचजन्यं पुनः वदामः पांचजन्यं हृषीकेशो पांचजन्यं हृषीकेशो देवदत्तं धनञ्जय देवदत्तं धनञ्जय पौण्ड्रं दद्मौ महाशङ्खम् पौण्ड्रं दद्मौ महाशङ्खम् भीमकर्मावृकोदरः भीमकर्मावृकोदरः अनन्तविजयं राजा अनन्तविजयं राजा कुन्तिपुत्रो युधिष्ठिरः कुन्तिपुत्रो युधिष्ठिरः नकुलः सहदेवश्च नकुलः सहदेवश्च सुघोषमणिपुष्पकौ सुघोषौ मणिपुष्पकौ पुनः अनन्तविजयं राजा अनन्तविजयं राजा कुन्तिपुत्रो युधिष्ठिरः कुन्तिपुत्रो युधिष्ठिरः नकुलः सहदेवश्च नकुलः सहदेवश्च सुघोषमणिपुष्पकौ सुघोष मणिपुष्पकौ आद्य एतत् षट् श्लोकाः अभवन् एतावत् पर्यन्तमेव कस्यपि उच्चारणस्य समस्या अस्ति चेत् एकैकशः द्वित्रः जनाः पुनः एतेषां षट् श्लोकानाम् उच्चारणं कुर्वन्तु प्रथमे तु विद्यालक्ष्मी एव करोतु आं महोदय भवती करोतु सर्वेपि ध्यानेन शृण्वन्तु आयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं पुरुवृद्धः पितामहः सिंहनादं विनद्योचैः शङ्खं दद्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च पणवानकगोमुखाः सहसेवाभ्यहन्यन्त सशब्दतुमुलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महती स्यन्दने स्थितो माधवः पाण्डवाश्चैव दिव्यौ शङ्खौ प्रधत्मतुः पाञ्चजन्यं हृषीकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ धन्यवादः बहु उत्तमम् इदानीं धन्यवादः
अस्तु धन्यवादः इदानीं महोदय। बहु सम्यक् एते श्लोकः सम्यक् कंठस्थीकरणीयः। इदानीम् आम्। अंजलि का अस्ति? अंजलि आं महोदय। इदानीं भवती वदतु। अनयेषु च सर्वेषु यथा भागमवस्थिता भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्ष पुरुरुद्ध पितामह सिंहनादं विनद्योच्चै शङ्खदद्मो प्रतापवान् ततः शङ्खाच्च भैर्यच्च प्रणवानको गोमुखा सहसैवाभ्यहन्तन्त्यः सशब्दुलो। इसका एतस्य शब्दं शुद्धम् उच्चारणं सहसैवाभ्यहन्यन्त। शुद्धम् उच्चारणं करोतु ध्यानेन। सहसैवाभ्यहन्यन्त हाँ। सह शब्दस्तु मूलोऽभवत् ततः श्वेतैर्हर्यै युक्ते महती स्यन्दने स्थितो माधवः पाण्डवश्चैव दिव्यो शङ्खो प्रदध्मुत्। हाँ, हरि ओम। माधवः पाण्डवश्चैव दिव्यो शङ्खो प्रदध्मतु। हाँ, दिव्यौ शङ्खौ किञ्चित् सम्यक् करोतु। दिव्यौ दिव्यौ शङ्खौ प्रदधमतु प्रदधमतु। दिव्यौ शङ्खो प्रदधमतु। प्रधमतोः प्रधमतुः। भवतु। अनन्तरं करोतु अभ्यासम्। अग्रे अग्रे वदतु। पाञ्चजन्य ऋषिकेशो देव पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जय पौण्ड्रोदध्यों महाशङ्ख भीमकर्माकरः। अनंत विजयं राजा कुंतीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुदोषमणि पुष्पकौ। हाँ, यहाँ आप ध्यान करें। यहाँ पर ऊपर अनुस्वार बिंदी होती है, उसको म बोलना होता है, उसको आप छोड़ रही है कहीं कहीं। यथा महाशंकम, पांचजन्यम, देवदत्तम, अनंत विजयम, मकार का ध्यान करेंगे। बहुत अच्छे। अभ्यास करेंगे तो बहुत अच्छा हो जाएगा। तो अब कौन बोलेगा? रमेश जी बोलेंगे। मैं बोलता हूँ। अरे हाँ, वदतु वदतु अन्तिमा। अयनेषु च सर्वेषु यथा भागं वस्थितः विश्वमेवाभिरक्षन्तु भवन्तः सर्वे एव हि तस्य संजयनहर्षं संजयनं हर्षं कुरुवृद्ध पितामह सिंहनादं विनद्योच्चै शङ्खं दद्मो प्रतापवान् शङ्खाश्च भैर्यश्च प्रणवानक गोमुखः सहसैवाभ्यहन्यन्त। सहसैवा। अब इसको धैर्य से बोले जरा। सहसैवाभ्यहन्यन्त। सहसैवाभ्यहन्यन्त। सशब्दस्मूलो अभवतः। अभवतः नहीं, अभवत्। ततः श्वेतार्ययुक्ते महती स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यो शङ्खो प्रदध्मतु।
पाञ्चजन्यं हृकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मो महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुस्तकः। अस्तु। रामनिवास जी, हरिओम। रामनिवास जी, हरिओम। हाँ जी रामनिवास महोदय कृपया अनम्यूट कुर्वन्तु। अनम्यूट एकः करोतु। कृष्णकुमार जी हस्तोत्तोलनं कृतवान् अस्ति महोदय, मन्ये एषः अस्तु तर्हि वक्तुमिच्छति। कृष्णकुमारः वदतु। अनम्यूट कृत्वा वदतु कृष्ण। अनम्यूट कृत्वा कृष्णकुमार वदतु। अयनेषु च सर्वेषु माइक किञ्चित् पार्श्वे करोतु, ध्वनिः बहु अल्पा। अयनेषु च सर्वेषु यथा भागम् अवस्थिताः विश्व एव अभिरक्षन्तु भवन्तः सर्व एव हि तस्य संजनयन् हर्षं कुरु विद्ध पितामह सिंहनादं विन्द्योच्चैः विनद्यो शङ्खं दद्मौ प्राप्तवान् ततः पणवानक गोमुखाः सहस्रेवाभ्यहन्यन्त ते शब्दस्तु मुलोऽभवत् ततः शीतैः हयैर्युक्ते महती स्यन्दने स्थितौ माधवा पाण्डवाश्चैव दिव्यौ शङ्खौ प्रदध्मतुः पाञ्चजन्यं हृषीकेशो देवदत्तं धनञ्जयः पौण्डरं दद्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ। बहुत सम्यक। कुतः भवान्? उत्तराखण्डतः। हरिओम। हिसारतः। किं करोति? स्नातकोत्तरे पठामि कुरुक्षेत्रे विश्वविद्यालये। एवं, कुरुक्षेत्र विश्वविद्यालयस्य छात्राः। सम्यक्। इतोपि सम्यक् अभ्यासः करणीयः। बहु उत्तमम्। अन्यः कश्चित् इदानीं स्वेच्छया रविदद्दि कश्चित् अस्ति हस्तोत्तोलनं कर्तुं? अन्यः न दृश्यते महोदय, न करोति अन्यः कश्चन। कश्चन रामनिवास महोदय अस्ति, पूनम शर्मा जी उक्तवती मन्ये, एषा तु विद्यालक्ष्मी जी उक्तवती, अंजलि जी, संजू आर्या भगिनी अस्ति एका। तर्हि संजू आर्या का अस्ति? वदतु सा एकवारम् अन्तिमा। इतः परं समापयामः। अनम्यूट करोतु संजू आर्या। नमो नमः महोदय, मम प्रथमकक्षा अस्ति इदानीम्। अहं न जातुं किं प्रचलति और बहु प्रयासं कृतवती। बहु समय पश्चात् अहं कनेक्ट अभवत्। महोदय कनेक्ट न भवति। भवती किं करोति? पठति वा? न महोदय, अहं DAV पुलिस पब्लिक विद्यालये जीन्दनगरे पाठयिष्यामि। अध्यापिका अस्मि अहम्। अस्तु, तर्हि प्रतिदिनं यथा समये उपस्थिति। तत्र भवत्याः नेट् समस्या स्यात् काचित्? तत्र समस्या नास्ति महोदय। उच्चारणं जानामि, परम् अहं लय न जानामि। लय विषये तु तत्र श्रवणं करणीयं भवति किल, तेनैव लयस्य ज्ञानमपि भविष्यति। आम् महोदय। इदानीम् अहं संस्कृत सम्भाषणशिबिरम् अपि करोमि। अस्तु, कुत्र? संस्कृतभारती वर्गाः प्रचलन्ति इदानीम्। हाँ, चलति। कुत्र, कस्मिन् वर्गे अस्ति? शिक्षकः कः अस्ति? पंकज महोदय। अस्तु, पंकज पांडे जी अस्ति। भवतु, सम्यक् अस्ति। भवत्याः यदि अग्रे पठितुम् इच्छा अस्ति तर्हि पंकज महोदयं वदतु, स
सा अस्मान् कथयिष्यति तदैव भवत्या वयं गीतायाः अत्र प्रवेशः अस्तु भवती तु प्रविष्टवती अस्ति भवतु महोदय सम्यक् अस्ति। वारं वारम् अस्माकं कक्षायां पङ्कज महोदय अवदत् कि तत्र प्रवेशं करोतु। अस्तु अस्तु भवतु सम्यक् अस्ति। तर्हि अद्य भवत्या प्रवेशः कृतः अद्य एव आगतवती मन्ये अत्र भवती। आं महोदय महोदय मम 5 वर्षीया बालिका अस्ति तो अहम् इच्छामि कि सा सम्पूर्ण गीता स्मरणं करिष्यति। का अस्ति बालिका? बालिका दिव्यांशी अस्ति महोदय। कस्य बालिका अस्ति? बालिका नाम दिव्यांशी अस्ति महोदय। भवत्याः बालिकपुत्री अस्ति वा? आं महोदय मम पुत्री अस्ति। भवतु तर्हि स्वयं भवती सिद्धा भवतु सापि करिष्यति। अस्तु तर्हि अहमपि कर्तुम् इच्छामि महोदय। भवतु भवत्यापि भविष्यति चिन्तां न करोतु अभ्यासेन सर्वं सिद्ध्यति अनाभ्यासे विषयं विद्या। आम् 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 अस्तु महोदय। रविदत्तजी इदानीं समापयामः। ओम महोदय यथा भवन्तः आज्ञापयन्ति। समयः कः जातः? समयः 7:15 जातम् अस्ति। इदानीं समयः प्रायः 4:04 अस्ति। अन्यापि कश्चित् अस्ति वा उच्चारणं कर्तुम् इच्छति स्वेच्छया? हरि ओम्। हरि ओम्। हरि ओम्। किं नाम भवतः महोदय? भवतु रविदत्तजी। ओम महोदय। इदानीं समापयामः। ओम महोदय समापयामः। तर्हि कल्याणमन्त्रेण समाप्ति करणीया। सर्वेषां धन्यवादाः यथा समयम् उपस्थिताः भवन्तु सर्वे। श्वः किं करणीयं? श्वः अत्र समापन कार्यक्रमः अपि अस्ति सम्भाषणवर्गस्य। आं महोदय तत्र समापन कार्यक्रमोऽपि वर्तते। पुनः यदि किञ्चित् समयपरिवर्तनम् अस्य स्यात् चेत् भवति चेत् तर्हि श्वः यदि समयपरिवर्तनं भवति तर्हि अत्र लिखामः सूचनायाम्। आमां वाट्सएप् गणे संस्थापयामः अनन्तरं। वाट्सएप् गणे स्थापयामः अनन्तरम्। ओम् आं तर्हि सर्वे ये प्रतिभागिनः अत्र समागताः सर्वेषां धन्यवादः। पुनः यदि संयोजने काचित् समस्या भवति तर्हि भवन्तः नूनमेव तत्र अस्माकं यद् वाट्सएप् गणः तत्र लेखनीयः। यदि समस्या भवति चेत् समस्यायाः उल्लेखः करणीयः तत्र भवतु। ओम् ओम् भवतु तर्हि इदानीं कल्याणमन्त्रेण समापयामः। पुनः एतेषाम् आडियो कृत्वा तत्र ध्वन्याङ्कनं कृत्वा सायं यावत् स्थापयिष्यामि। सर्वैः सम्यक् अभ्यासः करणीयः श्लोकानां। श्वः यदि परिवर्तनं भविष्यति तत्र व्यवस्थायां काचित् किमपि परिवर्तनं तर्हि सूचयामः तत्र। ओम् ओम् श्वः भवतः तत्र मध्याह्ने अस्ति वा कक्षा कार्यक्रमः कश्चित्? 4 एव समापन समारोहः अस्ति महोदय। अस्तु अत्र भट्टाचार्य शोध परिषद पक्षतः किमपि नास्ति मध्याह्ने? मध्याह्ने 11 भविष्यति। अस्तु भवतु तर्हि कल्याणमन्त्रेण समापयामः। सर्वेषां धन्यवादाः। अद्य भगवता राममन्दिरस्य पुनः तत्र निर्माणस्य कार्यमेतम् ऐतिहासिकं कार्यमध्ये जायते। अतः वयं सर्वेपि भगवन्तं प्रार्थयामः यथाशीघ्रम् एतत् कार्यं सम्पन्नं भवेत्। वयं सर्वेपि भारतीयाः बहु आनन्दिताः भवामः यत् एका तत्र ऐतिहासिकी घटना या 500 वर्षाणि पूर्वं तत्र विकृतिः आगता अस्माकं देशे। ते विधर्मिणः अस्माकं मन्दिरं त्रोटयित्वा तत्र किञ्चित् विकृतिं समुत्पाद्य तत्र मस्जिद् निर्माणं कृत्वा अस्माकं आराध्य देवस्य भगवता रामस्य मन्दिरस्य नाशं कृतवन्तः आसन्। इदानीं वयं तत्र पुनः विजयं प्राप्य इदानीं मन्दिरस्य निर्माणं सदैव भविष्यति इति वयं सर्वेपि भगवन्तं प्रार्थयामः। वयं यदा मन्दिरस्य दर्शनार्थमपि कदाचित् गच्छेयम् इति भवतु नाम प्रार्थयामः भगवन्तम् एषः कार्यक्रमः सफलः भवेत् इति सम्प्रार्थ्य भवतु। कल्याणमन्त्रं रविदत्तजी इदानीं। ओम सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु
मा कश्चित् दुःखभाग् भवेत्। भवेत्। ओम ओम शांति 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 शांति। शांति। नमस्ते सर्वेभ्यः। नमस्ते, नमो नमः। नमो नमः। मिलामः पुनः, नमो नमः। पुनः मिलामः। नमो नमः महोदय। अस्तु अस्तु, नमस्कारः। नमो नमः, श्वः मिलामः। नमस्कारः। सर्वं सर्वेभ्यः मङ्गलं, सर्वेषां मङ्गलं भवतु। नमो नमः। अस्तु।